प्रिय श्रोतारः नमस्कारः। प्रतिसप्ताहं प्रसार्यमाणस्य संस्कृत साप्ताहिकी कार्यक्रमस्य नवीनम् अंकम् आदाय अद्य भवतीनां च मनोरञ्जनाय उपस्थितोऽहं कार्यक्रमोद्घोषकः पुरुषोत्तम शर्मा। सर्वादौ सुभाषित प्रभागे वाल्मीकि रामायणात् उत्साहविषयकं सुभाषितम् एकम् अद्य प्रस्तौति मम सहयोगी रूपलाल शर्मा। शृण्मस्तावत् सुभाषितम्। उत्साहो बलवानार्य नास्त्युत्साहात् परं बलम् सोत्साहस्य च लोकेषु न किंचिदपि दुर्लभम्। अर्थात उत्साह श्रेष्ठ पुरुषों का बल है, उत्साह से बढ़कर और कोई बल नहीं है। उत्साहित व्यक्ति के लिए इस लोक में कुछ भी दुर्लभ नहीं है। सहृदयाः श्रोतारः, रामायणे अस्माकं संस्कृतेः विपुलं ज्ञानवैभवं सन्निहितमस्ति। अयमेव विचारः मनसि निधाय अस्माभिः उत्साहपूर्वकं कर्मपथि अग्रेसर्तव्यम्। अतः उत्साहपराः वयं साम्प्रतं प्रसंगं श्रोष्यामः। अत्र प्रभागे श्रीमता भगवता शंकराचार्य महोदयेन विरचितस्य दक्षिणामूर्तिस्तोत्रस्य पद्यं प्रस्तूयते संस्कृत संगीत निपुणेन मम सहयोगिना नरेन्द्रदत्त सेमवालेन। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये श्री दक्षिणामूर्तये श्री दक्षिणामूर्तये। मित्राणि, परमात्मनो वन्दनपरां श्रुतिमाकर्ण्य आत्मानं धन्यं मन्ये। अहोरात्रं वयम् अधिविश्वं प्रवर्तमानं घटनाक्रमान् विभिन्नासु भाषासु शृण्मः। साप्ताहिकं विवरणं साप्ताहिक्यो जगद्वार्ताः प्रस्तौति मम सहयोगिनी सुषमा कुमारी। प्रशासनेन पूर्वोत्तर क्षेत्र विकास मन्त्रालयस्य वित्तवर्ष 25,2000 अथ च 26,2000 वर्षं यावत् 13,000 कोटि रूप्यकात्मकाः योजनाः अभिसंस्तुताः सन्ति। केन्द्रीय गृहमन्त्रिणा अमितशाहेनोक्तं यत् अयोध्या राम मन्दिरस्य उद्घाटनं आगामि वर्षे जनवरी 1 दिनाङ्के भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना फ्रांसदेशीय राष्ट्रपतेः राजनयिक परामर्शदात्रा इमानुएल बान् सार्धं परिचर्चा विहितास्ति। भारत फ्रांस देशयोर्मध्ये महत्वपूर्ण प्रकरणेषु 36तमीयोपवेशनं सञ्जातम्। अजीत डोभालेन इमानुएल बानेन शिष्टमण्डलानां नेतृत्वं विहितमस्ति। केन्द्रेण झारखण्डे जैन तीर्थस्थले सम्मेद शिखरजी स्थले तत्रत्य पवित्रतां संरक्षयितुं सर्वाः पर्यटन गतिविधयः अवरुद्धाः सन्ति। भारतदेशः 30,उत्तर-2000 वर्षं यावत् 50 लाख टन वार्षिक हरित हाइड्रोजन उत्पादानां लक्ष्यम् अवश्यं प्राप्स्यति। श्रुतम् अस्माभिः साप्ताहिकं वृत्तजातं। ज्ञानविज्ञान परिपूर्णमस्ति संस्कृत वाङ्मयम्। संस्कृत समाराधकानां विदुषां महता परिश्रमेण ग्रन्थेषु निगूढं ज्ञानम् आधुनिके कालेऽपि न हि केवलं जीवति प्रत्युत तथैव उपयोगित्वं ग्राह्यं च वर्तते। अस्यामेव विद्वत् परम्परायां
सम्प्रति कार्यक्रमस्य ज्ञानविज्ञानाख्ये अग्रिमे अनुबन्धे जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य दर्शन विभागाध्यक्षः शास्त्री कौशलेन्द्रदासः निजज्ञानप्रकर्षेण अस्मान् उपकरिष्यति। भवता सह साक्षात्कारं साधयति मम सहयोगी सुरेशचन्द्र शर्मा। मान्याः सारस्वतसेविनः भक्त्यान्दोलनस्य प्रणेतारः युगान्तकारिणः दार्शनिकाः समन्वयवादी सन्तस्वरूपाः परम तपस्विनः श्रीरामानन्द सम्प्रदायस्य प्रवर्तकाः जगद्गुरु स्वामी रामानन्दाचार्याः जगति सन्त गुरु परम्परायाम् अतिविशिष्टाः। एतेषां भगवत स्वरूप सदृशाणाम् ईश स्वरूप जनितानां रामानन्दाचार्याणां जीवन दर्शन विषये संवादाय आकाशवाण्याम् अद्य अस्माभिः सह समुपस्थिताः सन्ति जयपुरस्थस्य जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य दर्शन विभागाध्यक्षाः युवशास्त्रज्ञाः आचार्याः कौशलेन्द्रदासवर्याः। कौशलेन्द्रदासवर्याणाम् आकाशवाण्याः एतस्मिन् संवाद कार्यक्रमे वयं स्वागतं कुर्मः। धन्यवादाः सुरेश शर्मा महोदयाः। सर्वेभ्यः श्रोतृवर्येभ्यः नमो नमः। आचार्य महाभागाः यथा वयं जानीमः यत् रामानन्दाचार्याणां जन्म जयन्ती माघ कृष्ण पक्षस्य सप्तम्यां तिथौ अर्थात् मासस्यास्य चतुर्दशे दिनाङ्के अशेषे हि देशे सोत्साहेन सश्रद्धेन च आमानयिष्यते। संवाद कार्यक्रमस्य एतस्य प्रथमे अंशे प्रश्नः यद् एतेषाम् आचार्यपादानां जन्म कुत्राभूत्, एतेषां गुरवः के आसन्, कृपया रामानन्दाचार्याणां जीवन दर्शन विषये विज्ञापयन्तु। अस्माकं समेषां भारतीयानाम् इदं परमं सौभाग्यम् अस्ति यत् अस्यां भारतभूमौ बहवः आचार्याः प्रादुर्बभूवुः। एषु आचार्येषु अन्यतमाः आचार्याः सन्ति जगद्गुरु श्रीमद् रामानन्दाचार्यवर्याः। एते आचार्याः प्रयागराजे जनिर्लब्ध्वा वाराणस्याम् आगत्य भक्तिसम्प्रदायं विस्तारयामासुः। एतेषां पितुर्नाम पण्डित श्री पुण्यसदन शर्मा, मातुश्च श्रीमती सुशीला देवी आसीत्। एतेषां जन्मनाम भगवत्पाद रामानन्दाचार्याणां तत्र जन्मनाम विषये यदा वयं चिन्तयामः तर्हि एतेषां बहूनि नामानि विभिन्नेषु ग्रन्थेषु अस्माभिः प्राप्यन्ते। परं यदा श्रीमद् राघवाचार्याणां सन्निधौ आगत्य एतेषां वैष्णवी दीक्षा जाता तदा एतेषां नाम रामानन्दः इति जातम्। तदा रामानन्दाचार्याणां शिक्षा दीक्षा वाराणस्याम् एव बभूव। एतेषाम् आचार्याः श्रीमद् राघवानन्दाचार्यवर्याः आसन्, ये वैष्णवसम्प्रदायस्य महान्तः आचार्याः तदानीम् आसन्। एतेषां समयः प्रायः 13 शताब्द्यामेव सर्वैः विद्वद्भिः स्वीक्रियते। परम् एतेषाम् आचार्याणाम् इदं वैशिष्ट्यमस्ति यत् एतेषाम् आचार्याणां सान्निध्ये तत्र भक्तिसम्प्रदायस्य विशेषतः रामभक्तेः यत् प्रचारः अभूत् तत्तु अनुपमम् अस्ति। अतः रामभक्ति विस्तारकरूपेण रामानन्दाचार्याः अस्माभिः सर्वदा एव स्मर्यन्ते सर्वैः वैष्णवैः भक्तैश्च सनातनधर्मावलम्बिभिः। सम्प्रति प्रश्नः यद् अस्माभिः श्रूयते यदेतेषां बहवः शिष्याः आसन्, एतेषां सिद्धान्तः कः? कृपया शिष्य परम्परादि विषये विचारान् उपस्थापयन्तु। वस्तुतः रामानन्दाचार्याणां बहवः शिष्याः बभूवुः। तेषु सर्वेषु शिष्येषु तेषां 12 शिष्याः प्रमुखाः सन्ति। येषां 12 शिष्याणां नामानि अस्माभिः भक्तमालादिग्रन्थेषु प्राप्यन्ते। तेषु अनन्तानन्दाचार्याः सन्ति, महात्मनः कबीरदासाः सन्ति, एवमेव सन्तः रविदासाः, महात्मनः धन्नाभक्ताः, सैनभक्ताः, पीपामहाराजाः, एतादृशाः बहवः भक्ताः तत्पदाश्रिताः शिष्याः सन्ति। 12 शिष्येषु 2 स्त्री
भक्ते तत्र स्तः एका पद्मावती अपरा च सुरसरी। वस्तुतः भगवत्पाद रामानन्दाचार्याणाम् अयं शास्त्रानुकूलो निर्णयः आसीत् यत् तेन वैष्णवमताब्ज भास्करे लिखिताः सर्वे प्रपत्तेरधिकारिणो मताः शक्ता विशक्ता पदयोर्जगत्प्रभुः नापेक्षते तत्र कुलं बलं च न चापि कालो न हि शुद्धतापि वा। जगत्प्रभोः भगवतः श्रीसीतासमन्वित रामचन्द्रस्य चरणारविन्देषु समेषां जीवानाम् अधिकारः अस्ति। कीदृशानां जीवानां? शक्ताः अशक्ताः। ये शक्ताः सन्ति अशक्ता वा स्युः तत्र नापेक्षते तत्र कुलं बलं च, कुलस्य बलस्य च तत्र अपेक्षा एव नास्ति। ये केऽपि जीवाः सन्ति ते सर्वेऽपि जीवाः भगवच्चरणौ अवाप्तुं सर्वेषां तत्र अधिकारः अस्ति। सर्वेऽपि सनातनाः जीवभूताः भगवदंशाः जीवाः भक्तुं प्राप्तुं भगवन्तं प्राप्तुं शक्नुवन्ति। अतः रामानन्दाचार्याणां सिद्धान्ते अस्पृश्यतायाः विषयः एव नास्ति। अतः रामानन्दाचार्याणां सिद्धान्ते विशिष्टाद्वैत सिद्धान्ते तेषां भक्ति संप्रदाये तत्र जात्याः अस्पृश्यतायाः वर्गस्य वर्णस्य वा चर्चा एव न भवति। इदमेव वैशिष्ट्यमस्ति श्रीमद् रामानन्दाचार्य प्रकल्पित भक्ति संप्रदायस्य। महोदयाः, संस्कृतभाषायाः प्रोन्नतये आचार्यैः कति ग्रन्थाः विरचिताः? एतेषां ग्रन्थानां विषये विज्ञापयन्तु। संस्कृतभाषायाः प्रोन्नतये आचार्यपादाः श्रीमद् रामानन्दाचार्यवर्याः ग्रन्थान् रचयामासु। तेषु ग्रन्थेषु अन्यतमम् अस्ति श्री आनन्दभाष्यम्। इदं हि आनन्दभाष्यं बादरायण विरचित ब्रह्मसूत्रोपरि भाष्यमस्ति। अस्मिन् भाष्ये श्रीमद्भिः आचार्यैः रामानन्द स्वामिभिः विशिष्टाद्वैत सिद्धान्तः स्वसिद्धान्तरूपेण संस्थापिताः। तत्र एवमेव भगवत्पाद रामानन्दाचार्यैः श्रीरामार्चा पद्धतिरिति नामकः ग्रन्थः विरचितः। तत्र भगवत्पाद रामानन्दाचार्यैः भगवतः श्रीरामचन्द्रस्य सपर्याविधिः वर्णिताः। एवमेव वैष्णवानां के नियमाः सन्ति, कथं तैः कालक्षेपः करणीयः, एवमेव किं जाप्यं किं न जाप्यं, किं तत्र कस्य केषां ग्रन्थानां पाठादिकरणीयम् इति विषयम् अवलम्ब्य आचार्यपादैः तत्र एकः महान् ग्रन्थः विरचितः। तद्ग्रन्थः अस्ति श्रीमद् वैष्णवमताब्जभास्करः। अतः वस्तुतः संस्कृतभाषायाः प्रोन्नतये आचार्यपादैः ये ग्रन्थाः विरचिताः सन्ति तदनु तेषां परम्परायां बहवः महान्तः सज्जनाः सन्ताः आसन्, यैः संस्कृतभाषायाः समृद्धये बहवः ग्रन्थाः विरचिताः सन्ति। तेषु आचार्यपादाः श्रीमद्भगवदाचार्याः सन्ति, एवमेव रघुवराचार्याः सन्ति, वैष्णवाचार्याः सन्ति। एते सर्वेपि आचार्याः प्रणम्याः। आचार्यवर्याः भवद्भिः अतीव सारल्येन ख्यापिता एतेषाम् आचार्यपादानां जीवनयात्रा। तदर्थम् आकाशवाणी पक्षतः भवद्भ्यः पौनः पुण्येन हार्दाः धन्यवादाः। धन्यवादाः सुरेश शर्मा महोदयाः। सर्वेभ्यः श्रोतृभ्यः पुनः पुनः नमस्कारान् वितीर्य विरमामि। संस्कृत प्रचाराय जगद्गुरोः रामानन्दाचार्यस्य व्यक्तित्वाधारितोऽयं साक्षात्कारः समेषां मनसि संस्कृत प्रचारं जनयेदिति कामनाम् आदाय इदानीम् अग्रेसरामः संस्कृत दर्शन प्रभागं प्रति, यत्र अधिविश्वं संस्कृत प्रचाराय विधीयमानं नाना गतिविधि सन्दर्भ ख्यापकम् इदं संस्कृतमयं विवरणम् उपस्थापयति मम सहयोगिनी लता वशिष्ठः। बिहार राज्यस्य संस्कृति विकास संस्थानेन जनवरी मासस्य 2 दिनांके विशिष्टं व्याख्यानम् आयोजितम्। व्याख्यानस्य विषयः आसीत् जीवने गीतायाः उपयोगिता। देहली प्रान्तस्य संस्कृत भारती शाखा अमृत महोत्सवान्तर्गतम् आयोज्यमानायाः व्याख्यानमालायाः 39अधिक100 व्याख्यानं दिसम्बर मासस्य अन्तिमे दिनांके आयोजितवती। व्याख्यानस्य विषयः आसीत् सांस्कृतिक साम्राज्यं विज्ञापनं चेति।
संस्कृति संस्कृत संस्थानस्य आन्ध्रप्रदेश प्रान्तद्वारा वैकुण्ठैकादश्याः अवसरे श्री विष्णु सहस्रनाम स्तोत्र पारायणं समनुष्ठितम्। जनवरी मासस्य द्वितीये दिनांके सायं 6 वादने राधाकृष्ण मन्दिरे एतदनुष्ठानं समाचरितम्। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये डॉ अनिल ईश्वरः ज्योतिष संकायाध्यक्षः अभवत्। असौ पूर्वं राघवेन्द्र संस्कृत महाविद्यालये प्रधानाचार्यः आसीत्। पद्मविभूषणः डॉ मुरली मनोहर जोशी महोदयः स्वीये 90तमे जन्मदिने जनवरी मासस्य 5 दिनांके नवदिल्ल्याम् अनेकान् शिक्षा संस्कृति संस्कृत चिकित्सा क्षेत्रीयान् विशिष्टजनान् सम्मानितवान्। धीमन्तः श्रोतारः, बालाः अस्माकं राष्ट्रस्य संस्कृतभाषायाश्च समुन्नायकाः। तेषाम् अभिव्यक्तिरपि संस्कृतकार्यक्रमे महत्वाधायिनी। अद्य बालमनोवल्लरीति भागे संस्कृतबालकवितां प्रस्तौति मम सहयोगिनी साधना शर्मा। बालाः कथं सन्ति? अतिशैत्यम्। अहम् उद्यानं गच्छामि। चलन्तु मया सह उद्याने क्रीडन्तु। अद्य अहं कवितां श्रावयामि। कवितायाः शीर्षकः अस्ति उद्यानं गच्छामि। उद्यानं गच्छामि, मित्रैः साकं क्रीडामि, मित्रैः सह एकीभूय लोककार्यं रचयामि। उद्यानं गच्छामि, उद्यानं गच्छामि, लोककार्यं रचयामि। सुमधुरां बालकवितां श्रुत्वा मोमुद्यते मम मनः। मित्राणि, अस्मासु एकत्वभावं भरति अस्मदीया सनातन संस्कृतिः। भाषामाध्यमेनैव एकत्वदित्वादिव्यवहारान् आश्रयामो वयम्। सत्यपि भाषागत वैविध्ये कथं देशः एकत्वं समाधत्ते इति जानीमः अग्रिमे एकं भारतं श्रेष्ठं भारतं प्रभागे, यत्र मम सहयोगिनी मुदितमना मुदिता वेतालः अद्य संस्कृत हिन्दी मराठी चेति भाषात्रयीम् अवलम्ब्य पुराणविषयकानि पञ्चवाक्यानि अस्मान् ज्ञापयति। प्रथमं वाक्यमस्ति पुराणस्य शाब्दिकः अर्थः कः। पहला वाक्य है पुराण का शाब्दिक अर्थ क्या है। मराठी में पुराण याचा अर्थ काय। द्वितीयं वाक्यमस्ति पुराण शब्दस्य अर्थः प्राचीनः अस्ति। दूसरा वाक्य है प्राचीन पुराण शब्द का अर्थ है। मराठी में पुराण या शब्दाचा अर्थ प्राचीन असं आहे। तृतीयं वाक्यमस्ति पुराणानां रचनायै कस्याः भाषायाः प्रयोगः अभवत्। तीसरा वाक्य है पुराणों की रचना के लिए किस भाषा का प्रयोग हुआ है। मराठी में पुराणांच्या रचनेसाठी कोणत्या भाषेचा प्रयोग झाला। चतुर्थं वाक्यमस्ति पुराणानां रचना मुख्यतः संस्कृत भाषायाम् अभवत्, परं कतिपय पुराणानि क्षेत्रीय भाषायामपि रचितानि। चौथा वाक्य है पुराणों की रचना मुख्यतः संस्कृत में हुई है, किंतु कुछ पुराण क्षेत्रीय भाषाओं में भी रचे गए हैं। मराठी में पुराणांची रचना मुख्यतः संस्कृत भाषेत झाली, पण काही पुराण क्षेत्रीय भाषेतही रचले गेले। पंचमं वाक्यमस्ति पुराणानां संख्या 18 सन्ति। पांचवा वाक्य है पुराणों की संख्या 18 है। मराठी में पुराणांची संख्या 18 आहे। धन्यवादाः। मित्राणि, अस्मासु एकत्वभावं भरति अस्मदीया सनातन संस्कृति। श्रोतारः, अस्मिन् सप्ताहे घटितानाम् इतिहासगतानां वृत्तानां स्मरणमुद्दिश्य इदानीं प्रस्तौमि आन्वीक्षिकीं प्रभागम्। कथं विलम्बः तावत् श्रूयन्ताम्। जनवरी प्रथमे दिने संस्कृतप्रेमी साहित्यकारश्च डॉ सम्पूर्णानन्दः जन्म अलभत्। जनवरी मासस्य तृतीये दिने सावित्रीबाई फुले जन्म अलभत्। ब्रेल लिपेः आविष्कर्तुः लुईस ब्रेल इत्यस्य जन्म जनवरी मासे चतुर्थे दिने अभवत्। प्रियश्रोतारः, कार्यक्रमस्य अभिनवतायै भवतां प्रतिक्रियाः अस्मान् प्रेरयन्ति। एतदर्थं वयं कृतज्ञतां प्रकटयामः। कार्यक्रमसम्बद्धाः स्वीय प्रतिक्रियाः ईमेल माध्यमेन प्रेषयितुं निवेद्यन्ते भवन्तः। अस्माकं ईमेल संकेतो वर्तते संस्कृत साप्ताहिकी SANSKRIT SAATTAA
HIKEE@gmail.com इति। साम्प्रतं तु समागतास्ति अस्य अंकस्य अवसानवेला। अधुना प्रयाणाय अनुज्ञापयन्तु। आगामि सप्ताहे नवमेकं रंजकम् अंकम् आदाय यथानियतं पुनः मिलामः। तावत्पर्यन्तं सर्वेभ्यः सादरम् अभिवादनम्। नमो नमः।